अथ प्रज्ञाविवर्धन कार्तिकेयस्तोत्रम्। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारः सेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीशः पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा नात्र कार्या विचारणा नात्र कार्या विचारणा। आ।